तन्नो भवद्वज्रमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि सुदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माख्यास्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तस्वीक्षाध्यायः सहनौ यदः सहनौ ब्रह्मवत्ससम् अतादस्सहुंहिताय उपनिषदुं व्याख्यास्यामः पञ्चस्वतीकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मं तामघातसंहिता इत्यासक्ष्यते तदादिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशस्सन्धिः वायुस्सन्तानम् इत्यदिलोकम् अदादिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्तानम् इत्यदिज्योतिषम् अदादिविद्यम् आचार्यपूर्वरूपम् अन्ते भास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्तानम् इत्यदिविद्यम् अथादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्तानम् इत्यदिप्रजम् अकाध्यात्मम् अतरागणुपूर्वरूपम् उत्तरागणुरुत्तररूपम् वाक्सन्धिः जिह्वासन्तानम् इत्यध्यात्मम् य एवमेका महासहुंहिता व्याख्याता वेदा सन्दीयते प्रजया वसुभिः ब्रह्मवत्तसेन अन्नाद्येन सुवर्गेण लोकेन यस्सन्दसां वृषभो विश्वरूपः छन्दोऽब्जोऽमृतात् ब्रह्मभूव तमेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणकोशोऽसि मेधया विहितः श्रुतं मे गोपाय वहन्ति विदन्वाना पूर्वानासीरमात्मनः वासागुंसि मम कावस्य अन्नपाने स सर्वदा ततो मे श्रियमावः सोमसां पशुभिः आमायन्तु ब्रह्मचारिणः स्वाहा यशोजने चारि स्वाहा श्रेयान्वस्त्रदोषानि स्वाहा अन्वावः प्रविशानि स्वाहा समावः प्रविश स्वाहा तस्मिन् सहस्रसागे निपकामन्तु युजे स्वाहा यदा प्रवतायन्ति यदा माता अहर्षरम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वदा स्वाहा अतिवेदोषि
प्रमाबाहि प्रमापद्यस्व भूर्भुवः सुवरिदिव एतास्तिस्रो व्याहृदयः आसाभुवस्मैतां चतुर्थीं महासमस्य प्रवेदयते मह इति तद्ब्रह्म स आत्मा अंगान्यन्या देवता भूरिति वा अयं लोकः भुवैत्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वा सर्वे लोका महीयन्ते भूरिति वै अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वा सर्वाणि ज्योतिषुंसि महीयन्ते भूरिति वायुः भुव इति सामानि सुवरिति यजोगुंसि मह इति ब्रह्म ब्रह्मणा वा सर्वे प्राणा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नो अन्नेन वा सर्वे प्राणा महीयन्ते चतस्रो व्याहृदयः आयो वेद स वेद ब्रह्म सर्वेस्मै देवा बलिमा वहन्ति स येषोऽन्तर्हृदय आकाशः अस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके यैषत्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते लोक्यशीर्षकबाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणे आप्नोति स्वाराध्यम् आप्नोति मनसस्पतिः वाक्पतिः चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति ब्रह्म सत्यात्मप्राणारामं मनानन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपहास्व पृथिव्यन्तरिक्षं ज्योतिषो वाङ्गलदिशाः अग्निर्वायुरादित्यचन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मं प्राणो व्यानो मानवुदानः समानः चक्षुश्रोत्रं मनो वाक्तग वत्सर्वमागुन्दग्नावाप्तिमध्या एतददिशाय ऋषिरवोचत् पान्तं वा इदं सर्वं पान्तेनैव पान्तर्गृह्णोदीति ओमिति ब्रह्म ओमितीदगुं सर्वम् ओमित्येतदनुकृतिः स्मव काव्यो श्रावयेत् श्रावयन्ति ओमिति सामानि गायन्ति ओं सोमिति शस्त्राणि सपुंसन्ति ओमित्यध्वर्युर्प्रतिघ्नं प्रतिगृह्णाति ओमिति ब्रह्मा सौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति कृतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च
तस्य स्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अदितयस्य स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजास्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजादिस्य स्वाध्याय प्रवचने च सत्यवचाराधीनः तमहिजवोनित्यवौषिष्टिः स्वाध्याय प्रवचने ये वेदिना कौमौखल्यः तत्तिदमः अहं वृक्षक्षरेरिव इत्यभृतं गिरेरिव ऊर्ध्वपवित्रो वादिनीव स्वमृतमस्मि त्रिविणगुंसवक्षसं युमेधा अमृतोऽर्चितः विदीप्सितङ्गो मेहवारुभजनं वेदमनुजाचार्यों देवाचिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायाः आचार्याय प्रियन्दनमाहृत्य प्रजानन्दम् आव्यासेत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् पूज्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवगुरुकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथिदेवो भव यान्यनवत्सानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्रयोभाष्यानि नो इतराणि एके शाश्वतश्रेयाहुंसो ब्राह्मणाः तेषां प्रयासनेन प्रश्वरितव्यं श्रद्धया ध्येयम् अश्रद्धया क्रिया ध्येयं क्रिया ध्येयं क्रिया ध्येयं संविदा ध्येयम् अतयदिते कर्म विचिकित्सा वा वृत्तविचिकित्सा